विश्वकर्म स्तोत्रम्। न भूमिर्न जलं चैव न तेजो न च वायवः नाकाशं च न वित्तं च न बुद्धीन्द्रियगोचराः न च ब्रह्मा न विष्णुश्च न रुद्रश्च तारकाः सर्वशून्या निरालम्बा स्वयंभूता विराटसत् सदा परात्मा विश्वात्मा विश्वकर्मा सदाशिवः श्रितमध्यतमध्यस्थं ब्रह्मादिसुरसेवितं लोकाध्यक्षं भजेऽहं त्वां विश्वकर्माणमव्ययम् प्राकादिदिङ्मुखोत्पन्नो सनकश्च सनातनः अभुवनस्य प्रत्नस्य सुपर्णस्य नमाम्यहम् अखिलभुवनबीजकारणं प्रणवतत्त्वं प्रणवमयं नमामि पञ्चवक्त्रं जटाधरं पञ्चदशविलोचनं सद्यो जाताननं श्वेतं च वामदेवं तु कृष्णकम् अघोरं रक्तवर्णं च तत्पुरुषं हरितप्रभम् ईशानं पीतवर्णं च शरीरं हेमवर्णकं दशबाहुं महाकायं कर्णकुण्डलशोभितं पीताम्बरं पुष्पमालं नागयज्ञोपवीतिनं रुद्राक्षमालासंयुक्तं व्याघ्रचर्मोत्तरीयकं पिनाकमक्षमालाञ्च नागशूलवराम्बुजम् वीणां डमरुकं बाणं शङ्खचक्रधरं तथा कोटिसूर्यप्रतीकाशं सर्वजीवदयापरं विश्वेशं विश्वकर्माणं विश्वनिर्माणकारिणं ऋषिभिः सनकाद्यैश्च संयुक्तं प्रणमाम्यहम् ऋषिभिः सनकाद्यैश्च संयुक्तं प्रणमाम्यहम् विश्वकर्मस्तोत्रं सम्पूर्णम् विश्वकर्माष्टकं निरञ्जनो निराकारः निर्विकल्पो मनोहरः निरामयो निजानन्दः निर्विघ्नाय नमो नमः अनादिरप्रमेयश्च अरूपश्च जयाजयः लोकरूपो जगन्नाथः विश्वकर्मन्नमो नमः नमो विश्वविहाराय नमो विश्वविहारिणे नमो विश्वविधाताय नमस्ते विश्वकर्मणे नमस्ते विश्वरूपाय विश्वभूताय ते नमः नमो विश्वात्मभूतात्मन् विश्वकर्मन्नमोऽस्तु ते विश्वायुर्विश्वकर्मा च विश्वमूर्तिः परात्परः विश्वनाथः पिता चैव विश्वकर्मन्नमोऽस्तु ते विश्वमङ्गलमाङ्गल्यः विश्वविद्याविनोदितः विश्वसञ्चारशाली च विश्वकर्मन्नमोऽस्तु ते विश्वैकविधवृक्षश्च विश्वशाखामहाविधः शाखोपशाखाश्च तथा तद्वृक्षो विश्वकर्मणः तद्वृक्षः फलसम्पूर्णः अक्षोभ्यश्च परात्परः अनुपमानो ब्रह्माण्डः बीजमोङ्कारमेव च अनुपमानो ब्रह्माण्डः बीजमोङ्कारमेव च विश्वकर्माष्टकं सम्पूर्णम् विश्वकर्मा नाम अष्टोत्तरशतकम्
श्रीगणेशाय नमः। अस्य श्रीविश्वकर्मनामाष्टोत्तरशतकस्तोत्रमन्त्रस्य ब्रह्मा ऋषिः श्रीविश्वकर्मा देवता। अनुष्टुप् छन्दः सर्वाभीष्टसिद्ध्यर्थं श्रीविश्वकर्मप्रीत्यर्थे जपे विनियोगः। अथ ध्यानम्। पञ्चाननो दशभुजाघृतवददीक्षः केयूरहारमणिकुण्डलचण्डतेजाः भस्माङ्कितो मणिमयासनसंस्थितोऽसौ सर्वेश्वरो वसतु मे हृदि विश्वकर्मा। ॐ विश्वकर्मा मनुस्त्वष्टा स्थाष्टि च स्थविरो ध्रुवः विष्णुर्वैश्वानरो योगी शिल्पाचार्यः क्रियापरः अमयि निर्भयः शान्तः सत्यव्यामः सतां प्रियः लोकाध्यक्षः सुराध्यक्षो वर्धो भयदो वरः मयो मन्द्रर्महातेजाः शिवयोगी हरिप्रियः कायदः कयदः कान्तः कुलीनः कौशलप्रदः दाता सत्यः स्वराड्विभुः गृहस्थाश्रमिणो मतिः वनवासी महामायो रूपाध्यक्षो ह्यचिन्तितः स्वापनः शाग्रसोचिन्त्यः कौशलः कर्मठो नरः जटिमुण्डी शिखी देवः संवृत्ताङ्गपिशाचराट् शास्त्रविधिर्विधिकरो लोके सह पावनः परः हरो बुद्धिप्रदोऽनन्तः सत्यसङ्कल्प ईश्वरः सत्यकामः सत्यरुचिः सत्यार्थः सम्भवः शिवः नादप्रियो बोधकर्ता करुणा श्रीरायुधप्रियः घना खड्गी ध्वजी वर्मी शूली चक्री कपालभृत् अजरो प्रणवो व्यक्तो व्यक्तः कृष्णो यजुर्डविः यज्ञयुज्यो महान् स्पष्टः सोयि सम्राड्भवो भवः नाथः शिल्पी कविः शूरो मुनिर्मौनी दिगम्बरः सर्वायुधिः सर्वसहः सर्वकृत्शङ्करप्रभुः इत्यष्टरशतसङ्ख्याभिर्नामभिः संस्तुतो मयः इत्यष्टशतनामेदं यः पठेन्नित्यसो नरः सोऽर्थी यशः समाप्नोति श्रेयः सकलसम्पदः सोऽर्थी यशः समाप्नोति श्रेयः सकलसम्पदः। विश्वकर्म स्तोत्रम्। न भूमिर्न जलं चैव न तेजो न च वायवः नाकाशं च न वित्तं च न बुद्धीन्द्रियगोचराः न च ब्रह्मा न विष्णुश्च न रुद्रश्च तारकाः सर्वशून्या निरालम्बा स्वयंभूता विराटसत् सदा परात्मा विश्वात्मा विश्वकर्मा सदाशिवः श्रितमध्यतमध्यस्थं ब्रह्मादिसुरसेवितं लोकाध्यक्षं भजेऽहं त्वां विश्वकर्माणमव्ययम् प्राकादिदिङ्मुखोत्पन्नो सनकश्च सनातनः अभुवनस्य प्रत्नस्य सुपर्णस्य नमाम्यहम् अखिलभुवनबीजकारणं प्रणवतत्त्वं प्रणवमयं नमामि पञ्चवक्त्रं जटाधरं पञ्चदशविलोचनं सद्यो जाताननं श्वेतं च वामदेवं तु कृष्णकम् अघोरं रक्तवर्णं च तत्पुरुषं हरितप्रभम् ईशानं पीतवर्णं च
शरीरं हेमवर्णकं दशबाहुं महाकायं कर्णकुण्डलशोभितं पीताम्बरं पुष्पमालं नागयज्ञोपवीतिनं रुद्राक्षमाला संयुक्तं व्याघ्रचर्मोत्तरीयकं पिनाकमक्षमालाञ्च नागशूलवराम्बुजं वीणां डमरुकं बाणं शङ्खचक्रधरं तथा कोटिसूर्यप्रतीकाशं सर्वजीवदयापरं विश्वेशं विश्वकर्माणं विश्वनिर्माणकारिणं ऋषिभिः सनकाद्यैश्च संयुक्तं प्रणमाम्यहम् ऋषिभिः सनकाद्यैश्च संयुक्तं प्रणमाम्यहम् विश्वकर्मस्तोत्रं सम्पूर्णम् विश्वकर्माष्टकं निरञ्जनो निराकारः निर्विकल्पो मनोहरः निरामयो निजानन्दः निर्विघ्नाय नमो नमः अनादिरप्रमेयश्च अरूपश्च जयाजयः लोकरूपो जगन्नाथः विश्वकर्मन्नमो नमः नमो विश्वविहाराय नमो विश्वविहारिणे नमो विश्वविधाताय नमस्ते विश्वकर्मणे नमस्ते विश्वरूपाय विश्वभूताय ते नमः नमो विश्वात्मभूतात्मन् विश्वकर्मन्नमोऽस्तु ते विश्वायुर्विश्वकर्मा च विश्वमूर्तिः परात्परः विश्वनाथः पिता चैव विश्वकर्मन्नमोऽस्तु ते विश्वमङ्गलमाङ्गल्यः विश्वविद्याविनोदितः विश्वसञ्चारशाली च विश्वकर्मन्नमोऽस्तु ते विश्वैकविधवृक्षश्च विश्वशाखामहाविधः शाखोपशाखाश्च तथा तद्वृक्षो विश्वकर्मणः तद्वृक्षः फलसम्पूर्णः अक्षोभ्यश्च परात्परः अनुपमानो ब्रह्माण्डः बीजमोङ्कारमेव च अनुपमानो ब्रह्माण्डः बीजमोङ्कारमेव च विश्वकर्माष्टकं सम्पूर्णम् विश्वकर्मा नाम अष्टोत्तरशतकम् श्रीगणेशाय नमः अस्य श्रीविश्वकर्मनामाष्टोत्तरशतकस्तोत्रमन्त्रस्य ब्रह्मा ऋषिः श्रीविश्वकर्मा देवता अनुष्टुप् छन्दः सर्वाभीष्टसिद्ध्यर्थं श्रीविश्वकर्मप्रीत्यर्थे जपे विनियोगः अथ ध्यानम् पञ्चाननो दशभुजाघृतवददीक्षः केयूरहारमणिकुण्डलचण्डतेजाः भस्माङ्कितो मणिमयासनसंस्थितोऽसौ सर्वेश्वरो वसतु मे हृदि विश्वकर्मा ॐ विश्वकर्मा मनुस्त्वष्टा स्थाष्टि च स्थविरो ध्रुवः विष्णुर्वैश्वानरो योगी शिल्पाचार्यः क्रियापरः अमयि निर्भयः शान्तः सत्यव्यामः सतां प्रियः लोकाध्यक्षः सुराध्यक्षो वर्धो भयदो वरः मयो मन्द्रर्महातेजाः शिवयोगी हरिप्रियः कायदः कयदः कान्तः कुलीनः कौशलप्रदः दाता सत्यः स्वराड्विभुः गृहस्थाश्रमिणो मतिः वनवासी महामायो
रूपाध्यक्षो ह्यचिन्तितः स्वापनः साग्रसोचिन्त्यः कौशलः कर्मठो नरः जटिमुण्डे शिखी देवः संवृत्ताङ्गपिशाचराट् शास्त्रविधिर्विधिकरो लोके सः पावनः परः हरो बुद्धिप्रदोऽनन्तः सत्यसङ्कल्प ईश्वरः सत्यकामः सत्यरुचिः सत्यार्थः सम्भवः शिवः नादप्रियो बोधकर्ता करुणा श्रीरायुधप्रियः घना खड्गी ध्वजी वर्मी शूली चक्री कपालभृत् अजरो प्रणवो व्यक्तो व्यक्तः कृष्णो यजुर्रविः यज्ञयुज्यो महान् स्पष्टः सोऽयि सम्राट् भवो भवः नाथः शिल्पी कविः शूरो मुनिर्मौनी दिगम्बरः सर्वायुधिः सर्वसहः सर्वकृत्शङ्करप्रभुः इत्यष्टरशतसङ्ख्याभिर्नामभिः संस्तुतो मयः इत्यष्टशतनामेदं यः पठेन्नित्यसो नरः सोऽर्थी यशः समाप्नोति श्रेयः सकलसम्पदः सोऽर्थी यशः समाप्नोति श्रेयः सकलसम्पदः विश्वकर्म स्तोत्रम् न भूमिर्न जलं चैव न तेजो न च वायवः नाकाशं च न वित्तं च न बुद्धीन्द्रियगोचराः न च ब्रह्मा न विष्णुश्च न रुद्रश्च तारकाः सर्वशून्या निरालम्बा स्वयंभूता विराटसत् सदा परात्मा विश्वात्मा विश्वकर्मा सदाशिवः श्रितमध्यतमध्यस्थं ब्रह्मादिसुरसेवितं लोकाध्यक्षं भजेऽहं त्वां विश्वकर्माणमव्ययम् प्राकादिदिङ्मुखोत्पन्नो सनकश्च सनातनः अभुवनस्य प्रत्नस्य सुपर्णस्य नमाम्यहम् अखिलभुवनबीजकारणं प्रणवतत्त्वं प्रणवमयं नमामि पञ्चवक्त्रं जटाधरं पञ्चदशविलोचनं सद्यो जाताननं श्वेतं च वामदेवं तु कृष्णकम् अघोरं रक्तवर्णं च तत्पुरुषं हरितप्रभम् ईशानं पीतवर्णं च शरीरं हेमवर्णकं दशबाहुं महाकायं कर्णकुण्डलशोभितं पीताम्बरं पुष्पमालं नागयज्ञोपवीतिनं रुद्राक्षमालासंयुक्तं व्याघ्रचर्मोत्तरीयकं पिनाकमक्षमालाञ्च नागशूलवराम्बुजं वीणां डमरुकं बाणं शङ्खचक्रधरं तथा कोटिसूर्यप्रतीकाशं सर्वजीवदयापरं विश्वेशं विश्वकर्माणं विश्वनिर्माणकारिणं ऋषिभिः सनकाद्यैश्च संयुक्तं प्रणमाम्यहम् ऋषिभिः सनकाद्यैश्च संयुक्तं प्रणमाम्यहम् विश्वकर्मस्तोत्रं सम्पूर्णम् विश्वकर्माष्टकं निरञ्जनो निराकारः निर्विकल्पो मनोहरः निरामयो निजानन्दः निर्विघ्नाय नमो नमः अनादिरप्रमेयश्च अरूपश्च जयाजयः
लोकरूपो जगन्नाथः विश्वकर्मन्नमो नमः। नमो विश्वविहाराय नमो विश्वविहारिणे नमो विश्वविधाताय नमस्ते विश्वकर्मणे नमस्ते विश्वरूपाय विश्वभूताय ते नमः। नमो विश्वात्मभूतात्मन् विश्वकर्मन्नमोऽस्तु ते। विश्वायुर्विश्वकर्मा च विश्वमूर्तिः परात्परः विश्वनाथः पिता चैव विश्वकर्मन्नमोऽस्तु ते। विश्वमङ्गलमाङ्गल्यः विश्वविद्याविनोदितः विश्वसञ्चारशाली च विश्वकर्मन्नमोऽस्तु ते। विश्वैकविधवृक्षश्च विश्वशाखामहाविधः शाखोपशाखाश्च तथा तद्वृक्षो विश्वकर्मणः। तद्वृक्षः फलसम्पूर्णः अक्षोभ्यश्च परात्परः अनुपमानो ब्रह्माण्डः बीजमोङ्कारमेव च। अनुपमानो ब्रह्माण्डः बीजमोङ्कारमेव च। विश्वकर्माष्टकं सम्पूर्णम्। विश्वकर्मा नाम अष्टोत्तरशतकम्। श्रीगणेशाय नमः। अस्य श्रीविश्वकर्मनामाष्टोत्तरशतकस्तोत्रमन्त्रस्य ब्रह्मा ऋषिः श्रीविश्वकर्मा देवता। अनुष्टुप् छन्दः सर्वाभीष्टसिद्ध्यर्थं श्रीविश्वकर्मप्रीत्यर्थे जपे विनियोगः। अथ ध्यानम्। पञ्चाननो दशभुजाघृतवददीक्षः केयूरहारमणिकुण्डलचण्डतेजाः भस्माङ्कितो मणिमयासनसंस्थितोऽसौ सर्वेश्वरो वसतु मे हृदि विश्वकर्मा। ॐ विश्वकर्मा मनुस्त्वष्टा स्थाष्टि च स्थविरो ध्रुवः विष्णुर्वैश्वानरो योगी शिल्पाचार्यः क्रियापरः अमयि निर्भयः शान्तः सत्यव्यामः सतां प्रियः लोकाध्यक्षः सुराध्यक्षो वर्धो भयदो वरः मयो मन्द्रर्महातेजाः शिवयोगी हरिप्रियः कायदः कयदः कान्तः कुलीनः कौशलप्रदः दाता सत्यः स्वराड्विभुः गृहस्थाश्रमिणो मतिः वनवासी महामायो रूपाध्यक्षो ह्यचिन्तितः स्वापनः शाग्रशोचिन्त्यः कौशलः कर्मठो नरः जटिमुण्डी शिखी देवः संवृत्ताङ्गपिशाचराट् शास्त्रविधिर्विधिकरो लोकेशः पावनः परः हरो बुद्धिप्रदोऽनन्तः सत्यसङ्कल्प ईश्वरः सत्यकामः सत्यरुचिः सत्यार्थः सम्भवः शिवः नादप्रियो बोधकर्ता करुणा श्रीरायुधप्रियः घना खड्गी ध्वजी वर्मी शूली चक्री कपालभृत् अजरो प्रणवो व्यक्तो व्यक्तः कृष्णो यजुर्डविः यज्ञयुज्यो महान् स्पष्टः सोयि सम्राड्भवो भवः नाथः शिल्पी कविः शूरो मुनिर्मौनी दिगम्बरः सर्वायुधिः सर्वसहः सर्वकृत्शङ्करप्रभुः इत्यष्टरशतसङ्ख्याभिर्नामभिः संस्तुतो मयः इत्यष्टशतनामेदं यः पठेन्नित्यसो नरः सोऽर्थी यशः समाप्नोति श्रेयः सकलसम्पदः
शोऽर्थे यशः समाप्नोति श्रेयः सकलसम्पदः। विश्वकर्म स्तोत्रम् न भूमिर्न जलं चैव न तेजो न च वायवः नाकाशं च न वित्तं च न बुद्धीन्द्रियगोचराः न च ब्रह्मा न विष्णुश्च न रुद्रश्च तारकाः सर्वशून्या निरालम्बा स्वयंभूता विराटसत् सदा परात्मा विश्वात्मा विश्वकर्मा सदाशिवः। श्रितमध्यतमध्यस्थं ब्रह्मादिसुरसेवितं लोकाध्यक्षं भजेऽहं त्वां विश्वकर्माणमव्ययम्। प्राकादिदिङ्मुखोत्पन्नो सनकश्च सनातनः अभुवनस्य प्रत्नस्य सुपर्णस्य नमाम्यहम्। अखिलभुवनबीजकारणं प्रणवतत्त्वं प्रणवमयं नमामि। पञ्चवक्त्रं जटाधरं पञ्चदशविलोचनं सद्यो जाताननं श्वेतं च वामदेवं तु कृष्णकम् अघोरं रक्तवर्णं च तत्पुरुषं हरितप्रभम् ईशानं पीतवर्णं च शरीरं हेमवर्णकं दशबाहुं महाकायं कर्णकुण्डलशोभितं पीताम्बरं पुष्पमालं नागयज्ञोपवीतिनं रुद्राक्षमाला संयुक्तं व्याघ्रचर्मोत्तरीयकं पिनाकमक्षमालाञ्च नागशूलवराम्बुजम् वीणां डमरुकं बाणं शङ्खचक्रधरं तथा कोटिसूर्यप्रतीकाशं सर्वजीवदयापरं विश्वेशं विश्वकर्माणं विश्वनिर्माणकारिणं ऋषिभिः सनकाद्यैश्च संयुक्तं प्रणमाम्यहम्। ऋषिभिः सनकाद्यैश्च संयुक्तं प्रणमाम्यहम्। विश्वकर्मस्तोत्रं सम्पूर्णम्। विश्वकर्माष्टकं निरञ्जनो निराकारः निर्विकल्पो मनोहरः निरामयो निजानन्दः निर्विघ्नाय नमो नमः। अनादिरप्रमेयश्च अरूपश्च जयाजयः लोकरूपो जगन्नाथः विश्वकर्मन्नमो नमः। नमो विश्वविहाराय नमो विश्वविहारिणे नमो विश्वविधाताय नमस्ते विश्वकर्मणे नमस्ते विश्वरूपाय विश्वभूताय ते नमः। नमो विश्वात्मभूतात्मन् विश्वकर्मन्नमोऽस्तु ते। विश्वायुर्विश्वकर्मा च विश्वमूर्तिः परात्परः विश्वनाथः पिता चैव विश्वकर्मन्नमोऽस्तु ते। विश्वमङ्गलमाङ्गल्यः विश्वविद्याविनोदितः विश्वसञ्चारशाली च विश्वकर्मन्नमोऽस्तु ते। विश्वैकविधवृक्षश्च विश्वशाखामहाविधः शाखोपशाखाश्च तथा तद्वृक्षो विश्वकर्मणः। तद्वृक्षः फलसम्पूर्णः अक्षोभ्यश्च परात्परः अनुपमानो ब्रह्माण्डः बीजमोङ्कारमेव च। अनुपमानो ब्रह्माण्डः बीजमोङ्कारमेव च।
विश्वकर्माष्टकं सम्पूर्णम्। विश्वकर्मा नाम अष्टोत्तरशतकम्। श्रीगणेशाय नमः। अस्य श्रीविश्वकर्मनामाष्टोत्तरशतकस्तोत्रमन्त्रस्य ब्रह्मा ऋषिः श्रीविश्वकर्मा देवता। अनुष्टुप् छन्दः सर्वाभीष्टसिद्ध्यर्थम् श्रीविश्वकर्मप्रीत्यर्थे जपे विनियोगः। अथ ध्यानम्। पञ्चाननो दशभुजाघृतवददीक्षः केयूरहारमणिकुण्डलचण्डतेजाः भस्माङ्कितो मणिमयासनसंस्थितोऽसौ सर्वेश्वरो वसतु मे हृदि विश्वकर्मा। ॐ विश्वकर्मा मनुस्त्वष्टा स्थाष्टि च स्थविरो ध्रुवः विष्णुर्वैश्वानरो योगे शिल्पाचार्यः क्रियापरः अमयि निर्भयः शान्तः सत्यव्यामः सतां प्रियः लोकाध्यक्षः सुराध्यक्षो वर्धो भयदो वरः मयो मन्द्रर्महातेजाः शिवयोगी हरिप्रियः कायदः कयदः कान्तः कुलीनः कौशलप्रदः दाता सत्यः स्वराड्विभुः गृहस्थाश्रमिणो मतिः वनवासी महामायो रूपाध्यक्षो ह्यचिन्तितः स्वापनः शाग्रशोचिन्त्यः कौशलः कर्मठो नरः जटिमुण्डे शिखी देवः संवृत्ताङ्गपिशाचराट् शास्त्रविधिर्विधिकरो लोकेशः पावनः परः हरो बुद्धिप्रदोऽनन्तः सत्यसङ्कल्प ईश्वरः सत्यकामः सत्यरुचिः सत्यार्थः सम्भवः शिवः नादप्रियो बोधकर्ता करुणा श्रीरायुधप्रियः घना खड्गी ध्वजी वर्मी शूली चक्री कपालभृत् अजरो प्रणवो व्यक्तो व्यक्तः कृष्णो यजुर्डविः यज्ञयुज्यो महान् स्पष्टः सोयि सम्राड्भवो भवः नाथः शिल्पी कविः शूरो मुनिर्मौनी दिगम्बरः सर्वायुधिः सर्वसहः सर्वकृत्शङ्करप्रभुः इत्यष्टरशतसङ्ख्याभिर्नामभिः संस्तुतो मयः इत्यष्टशतनामेदं यः पठेन्नित्यसो नरः सोऽर्थी यशः समाप्नोति श्रेयः सकलसम्पदः सोऽर्थी यशः समाप्नोति श्रेयः सकलसम्पदः। विश्वकर्म स्तोत्रम्। न भूमिर्न जलं चैव न तेजो न च वायवः नाकाशं च न वित्तं च न बुद्धीन्द्रियगोचराः न च ब्रह्मा न विष्णुश्च न रुद्रश्च तारकाः सर्वशून्या निरालम्बा स्वयंभूता विराटसत् सदा परात्मा विश्वात्मा विश्वकर्मा सदाशिवः श्रितमध्यतमध्यस्थं ब्रह्मादिसुरसेवितं लोकाध्यक्षं भजेऽहं त्वां विश्वकर्माणमव्ययम् प्राकादिदिङ्मुखोत्पन्नो सनकश्च सनातनः अभुवनस्य प्रत्नस्य सुपर्णस्य नमाम्यहम् अखिलभुवनबीजकारणं प्रणवतत्त्वं प्रणवमयं नमामि पञ्चवक्त्रं जटाधरं पञ्चदशविलोचनं सद्यो जाताननं श्वेतं च वामदेवं तु कृष्णकं
अघोरं रक्तवर्णं च तत्पुरुषं हरितप्रभम् ईशानं पीतवर्णं च शरीरं हेमवर्णकं दशबाहुं महाकायं कर्णकुण्डलशोभितं पीताम्बरं पुष्पमालं नागयज्ञोपवीतिनं रुद्राक्षमाला संयुक्तं व्याघ्रचर्मोत्तरीयकं पिनाकमक्षमालाञ्च नागशूलवराम्बुजं वीणां डमरुकं बाणं शङ्खचक्रधरं तथा कोटिसूर्यप्रतीकाशं सर्वजीवदयापरं विश्वेशं विश्वकर्माणं विश्वनिर्माणकारिणं ऋषिभिः सनकाद्यैश्च संयुक्तं प्रणमाम्यहम् ऋषिभिः सनकाद्यैश्च संयुक्तं प्रणमाम्यहम् विश्वकर्मस्तोत्रं सम्पूर्णम् विश्वकर्माष्टकं निरञ्जनो निराकारः निर्विकल्पो मनोहरः निरामयो निजानन्दः निर्विघ्नाय नमो नमः अनादिरप्रमेयश्च अरूपश्च जयाजयः लोकरूपो जगन्नाथः विश्वकर्मन्नमो नमः नमो विश्वविहाराय नमो विश्वविहारिणे नमो विश्वविधाताय नमस्ते विश्वकर्मणे नमस्ते विश्वरूपाय विश्वभूताय ते नमः नमो विश्वात्मभूतात्मन् विश्वकर्मन्नमोऽस्तु ते विश्वायुर्विश्वकर्मा च विश्वमूर्तिः परात्परः विश्वनाथः पिता चैव विश्वकर्मन्नमोऽस्तु ते विश्वमङ्गलमाङ्गल्यः विश्वविद्याविनोदितः विश्वसञ्चारशाली च विश्वकर्मन्नमोऽस्तु ते विश्वैकविधवृक्षश्च विश्वशाखामहाविधः शाखोपशाखाश्च तथा तद्वृक्षो विश्वकर्मणः तद्वृक्षः फलसम्पूर्णः अक्षोभ्यश्च परात्परः अनुपमानो ब्रह्माण्डः बीजमोङ्कारमेव च अनुपमानो ब्रह्माण्डः बीजमोङ्कारमेव च विश्वकर्माष्टकं सम्पूर्णम् विश्वकर्मा नाम अष्टोत्तरशतकं श्रीगणेशाय नमः अस्य श्रीविश्वकर्मनामाष्टोत्तरशतकस्तोत्रमन्त्रस्य ब्रह्मा ऋषिः श्रीविश्वकर्मा देवता अनुष्टुप् छन्दः सर्वाभीष्टसिद्ध्यर्थं श्रीविश्वकर्मप्रीत्यर्थे जपे विनियोगः अथ ध्यानं पञ्चाननो दशभुजाघृतवददीक्षः केयूरहारमणिकुण्डलचण्डतेजाः भस्माङ्कितो मणिमयासनसंस्थितोऽसौ सर्वेश्वरो वसतु मे हृदि विश्वकर्मा ॐ विश्वकर्मा मनुस्त्वष्टा स्थाष्टि च स्थविरो ध्रुवः विष्णुर्वैश्वानरो योगे शिल्पाचार्यः क्रियापरः अमयि निर्भयः शान्तः सत्यव्यामः सतां प्रियः लोकाध्यक्षः सुराध्यक्षो वर्धो भयदो वरः मयो मन्द्रर्महातेजाः शिवयोगी हरिप्रियः कायदः कयदः कान्तः कुलीनः कौशलप्रदः
दाता सत्यः स्वराड्विभुः गृहस्थाश्रमिणो मतिः वनवासी महामायो रूपाध्यक्षो ह्यचिन्तितः स्वापनः शाघ्रशोचिन्त्यः कौशलः कर्मठो नरः जटिमुण्डे शिखी देवः संवृत्ताङ्गपिशाचराट् शास्त्रविधिर्विधिकरो लोके सह पावनः परः हरो बुद्धिप्रदोऽनन्तः सत्यसङ्कल्प ईश्वरः सत्यकामः सत्यरुचिः सत्यार्थः सम्भवः शिवः नादप्रियो बोधकर्ता करुणा श्रीरायुधप्रियः घनाखड्गे ध्वजी वर्मी शूली चक्री कपालभृत् अजरो प्रणवो व्यक्तो व्यक्तः कृष्णो यजुर्रविः यज्ञयुज्यो महान् स्पष्टः सोऽयि सम्राड्भवो भवः नाथः शिल्पी कविः शूरो मुनिर्मौनी दिगम्बरः सर्वायुधिः सर्वसहः सर्वकृत्शङ्करप्रभुः इत्यष्टरशतसङ्ख्याभिर्नामभिः संस्तुतो मयः इत्यष्टशतनामेदं यः पठेन्नित्यसो नरः सोऽर्थी यशः समाप्नोति श्रेयः सकलसम्पदः सोऽर्थी यशः समाप्नोति श्रेयः सकलसम्पदः विश्वकर्म स्तोत्रम् न भूमिर्न जलं चैव न तेजो न च वायवः नाकाशं च न वित्तं च न बुद्धीन्द्रियगोचराः न च ब्रह्मा न विष्णुश्च न रुद्रश्च तारकाः सर्वशून्या निरालम्बा स्वयंभूता विराटसत् सदा परात्मा विश्वात्मा विश्वकर्मा सदाशिवः श्रितमध्यतमध्यस्थं ब्रह्मादिसुरसेवितं लोकाध्यक्षं भजेऽहं त्वां विश्वकर्माणमव्ययम् प्राकादिदिङ्मुखोत्पन्नो सनकश्च सनातनः अभुवनस्य प्रत्नस्य सुपर्णस्य नमाम्यहम् अखिलभुवनबीजकारणं प्रणवतत्त्वं प्रणवमयं नमामि पञ्चवक्त्रं जटाधरं पञ्चदशविलोचनं सद्यो जाताननं श्वेतं च वामदेवं तु कृष्णकम् अघोरं रक्तवर्णं च तत्पुरुषं हरितप्रभम् ईशानं पीतवर्णं च शरीरं हेमवर्णकं दशबाहुं महाकायं कर्णकुण्डलशोभितं पीताम्बरं पुष्पमालं नागयज्ञोपवीतिनं रुद्राक्षमाला संयुक्तं व्याघ्रचर्मोत्तरीयकं पिनाकमक्षमालाञ्च नागशूलवराम्बुजं वीणां डमरुकं बाणं शङ्खचक्रधरं तथा कोटिसूर्यप्रतीकाशं सर्वजीवदयापरं विश्वेशं विश्वकर्माणं विश्वनिर्माणकारिणं ऋषिभिः सनकाद्यैश्च संयुक्तं प्रणमाम्यहम् ऋषिभिः सनकाद्यैश्च संयुक्तं प्रणमाम्यहम् विश्वकर्मस्तोत्रं सम्पूर्णम् विश्वकर्माष्टकम् निरञ्जनो निराकारः निर्विकल्पो मनोहरः निरामयो निजानन्दः
निर्विघ्नाय नमो नमः। अनादिरप्रमेयश्च अरूपश्च जयाजयः लोकरूपो जगन्नाथः विश्वकर्मन्नमो नमः। नमो विश्वविहाराय नमो विश्वविहारिणे नमो विश्वविधाताय नमस्ते विश्वकर्मणे नमस्ते विश्वरूपाय विश्वभूताय ते नमः। नमो विश्वात्मभूतात्मन् विश्वकर्मन्नमोऽस्तु ते। विश्वायुर्विश्वकर्मा च विश्वमूर्तिः परात्परः विश्वनाथः पिता चैव विश्वकर्मन्नमोऽस्तु ते। विश्वमङ्गलमाङ्गल्यः विश्वविद्याविनोदितः विश्वसञ्चारशाली च विश्वकर्मन्नमोऽस्तु ते। विश्वैकविधवृक्षश्च विश्वशाखामहाविधः शाखोपशाखाश्च तथा तद्वृक्षो विश्वकर्मणः। तद्वृक्षः फलसम्पूर्णः अक्षोभ्यश्च परात्परः अनुपमानो ब्रह्माण्डः बीजमोङ्कारमेव च। अनुपमानो ब्रह्माण्डः बीजमोङ्कारमेव च। विश्वकर्माष्टकं सम्पूर्णम्। विश्वकर्मा नाम अष्टोत्तरशतकम्। श्रीगणेशाय नमः। अस्य श्रीविश्वकर्मनामाष्टोत्तरशतकस्तोत्रमन्त्रस्य ब्रह्मा ऋषिः श्रीविश्वकर्मा देवता। अनुष्टुप् छन्दः सर्वाभीष्टसिद्ध्यर्थं श्रीविश्वकर्मप्रीत्यर्थे जपे विनियोगः। अथ ध्यानम्। पञ्चाननो दशभुजाघृतवददीक्षः केयूरहारमणिकुण्डलचण्डतेजाः भस्माङ्कितो मणिमयासनसंस्थितोऽसौ सर्वेश्वरो वसतु मे हृदि विश्वकर्मा। ॐ विश्वकर्मा मनुस्त्वष्टा स्थाष्टि च स्थविरो ध्रुवः विष्णुर्वैश्वानरो योगी शिल्पाचार्यः क्रियापरः अमयि निर्भयः शान्तः सत्यव्यामः सतां प्रियः लोकाध्यक्षः सुराध्यक्षो वर्धो भयदो वरः मयो मन्द्रर्महातेजाः शिवयोगी हरिप्रियः कायदः कयदः कान्तः कुलीनः कौशलप्रदः दाता सत्यः स्वराड्विभुः गृहस्थाश्रमिणो मतिः वनवासी महामायो रूपाध्यक्षो ह्यचिन्तितः स्वापनः शाघ्रशोचिन्त्यः कौशलः कर्मठो नरः जटिमुण्डी शिखी देवः संवृत्ताङ्गपिशाचराट् शास्त्रविधिर्विधिकरो लोके सह पावनः परः हरो बुद्धिप्रदोऽनन्तः सत्यसङ्कल्प ईश्वरः सत्यकामः सत्यरुचिः सत्यार्थः सम्भवः शिवः नादप्रियो बोधकर्ता करुणा श्रीरायुधप्रियः घना खड्गी ध्वजी वर्मी शूली चक्री कपालभृत् अजरो प्रणवो व्यक्तो व्यक्तः कृष्णो यजुर्रविः यज्ञयुज्यो महान् स्पष्टः सोयि सम्राड्भवो भवः नाथः शिल्पी कविः शूरो मुनिर्मौनी दिगम्बरः सर्वायुधिः सर्वसहः सर्वकृत्शङ्करप्रभुः इत्यष्टरशतसङ्ख्याभिर्नामभिः संस्तुतो मयः इत्यष्टशतनामेदं यः पठेन्नित्यसो नरः
सोऽर्थी यशः समाप्नोति श्रेयः सकलसम्पदः। सोऽर्थी यशः समाप्नोति श्रेयः सकलसम्पदः। विश्वकर्मैस्तोत्रम् न भूमिर्न जलं चैव न तेजो न च वायवः नाकाशं च न वित्तं च न बुद्धीन्द्रियगोचराः न च ब्रह्मा न विष्णुश्च न रुद्रश्च तारकाः सर्वशून्या निरालम्बा स्वयंभूता विराटसत् सदा परात्मा विश्वात्मा विश्वकर्मा सदाशिवः। श्रितमध्यतमध्यस्थं ब्रह्मादिसुरसेवितं लोकाध्यक्षं भजेऽहं त्वां विश्वकर्माणमव्ययम्। प्राकादिदिङ्मुखोत्पन्नो सनकश्च सनातनः अभुवनस्य प्रत्नस्य सुपर्णस्य नमाम्यहम्। अखिलभुवनबीजकारणं प्रणवतत्त्वं प्रणवमयं नमामि। पञ्चवक्त्रं जटाधरं पञ्चदशविलोचनं सद्यो जाताननं श्वेतं च वामदेवं तु कृष्णकम् अघोरं रक्तवर्णं च तत्पुरुषं हरितप्रभम् ईशानं पीतवर्णं च शरीरं हेमवर्णकं दशबाहुं महाकायं कर्णकुण्डलशोभितं पीताम्बरं पुष्पमालं नागयज्ञोपवीतिनं रुद्राक्षमाला संयुक्तं व्याघ्रचर्मोत्तरीयकं पिनाकमक्षमालाञ्च नागशूलवराम्बुजं वीणां डमरुकं बाणं शङ्खचक्रधरं तथा कोटिसूर्यप्रतीकाशं सर्वजीवदयापरं विश्वेशं विश्वकर्माणं विश्वनिर्माणकारिणं ऋषिभिः सनकाद्यैश्च संयुक्तं प्रणमाम्यहम्। ऋषिभिः सनकाद्यैश्च संयुक्तं प्रणमाम्यहम्। विश्वकर्मस्तोत्रं सम्पूर्णम्। विश्वकर्माष्टकम् निरञ्जनो निराकारः निर्विकल्पो मनोहरः निरामयो निजानन्दः निर्विघ्नाय नमो नमः। अनादिरप्रमेयश्च अरूपश्च जयाजयः लोकरूपो जगन्नाथः विश्वकर्मन्नमो नमः। नमो विश्वविहाराय नमो विश्वविहारिणे नमो विश्वविधाताय नमस्ते विश्वकर्मणे नमस्ते विश्वरूपाय विश्वभूताय ते नमः। नमो विश्वात्मभूतात्मन् विश्वकर्मन्नमोऽस्तु ते। विश्वायुर्विश्वकर्मा च विश्वमूर्तिः परात्परः विश्वनाथः पिता चैव विश्वकर्मन्नमोऽस्तु ते। विश्वमङ्गलमाङ्गल्यः विश्वविद्याविनोदितः विश्वसञ्चारशाली च विश्वकर्मन्नमोऽस्तु ते। विश्वैकविधवृक्षश्च विश्वशाखामहाविधः शाखोपशाखाश्च तथा तद्वृक्षो विश्वकर्मणः। तद्वृक्षः फलसम्पूर्णः अक्षोभ्यश्च परात्परः अनुपमानो ब्रह्माण्डः बीजमोङ्कारमेव च। अनुपमानो ब्रह्माण्डः
बीजमोङ्कारमेव च विश्वकर्माष्टकं सम्पूर्णम् विश्वकर्मा नाम अष्टोत्तरशतकं श्रीगणेशाय नमः। अस्य श्रीविश्वकर्मनामाष्टोत्तरशतकस्तोत्रमन्त्रस्य ब्रह्मा ऋषिः श्रीविश्वकर्मा देवता अनुष्टुप् छन्दः सर्वाभीष्टसिद्ध्यर्थं श्रीविश्वकर्मप्रीत्यर्थे जपे विनियोगः। अथ ध्यानम् पञ्चाननो दशभुजाघृतवददीक्षः केयूरहारमणिकुण्डलचण्डतेजाः भस्माङ्कितो मणिमयासनसंस्थितोऽसौ सर्वेश्वरो वसतु मे हृदि विश्वकर्मा। ॐ विश्वकर्मा मनुस्त्वष्टा स्थाष्टि च स्थविरो ध्रुवः विष्णुर्वैश्वानरो योगी शिल्पाचार्यः क्रियापरः अमयि निर्भयः शान्तः सत्यव्यामः सतां प्रियः लोकाध्यक्षः सुराध्यक्षो वर्धो भयदो वरः मयो मन्द्रर्महातेजाः शिवयोगी हरिप्रियः कायदः कयदः कान्तः कुलीनः कौशलप्रदः दाता सत्यः स्वराड्विभुः गृहस्थाश्रमिणो मतिः वनवासी महामायो रूपाध्यक्षो ह्यचिन्तितः स्वापनः शाग्रशोचिन्त्यः कौशलः कर्मठो नरः जटिमुण्डी शिखी देवः संवृत्ताङ्गपिशाचराट् शास्त्रविधिर्विधिकरो लोकेशः पावनः परः हरो बुद्धिप्रदोऽनन्तः सत्यसङ्कल्प ईश्वरः सत्यकामः सत्यरुचिः सत्यार्थः सम्भवः शिवः नादप्रियो बोधकर्ता करुणा श्रीरायुधप्रियः घना खड्गी ध्वजी वर्मी शूली चक्री कपालभृत् अजरो प्रणवो व्यक्तो व्यक्तः कृष्णो यजुर्रविः यज्ञयुज्यो महान् स्पष्टः सोयि सम्राड्भवो भवः नाथः शिल्पी कविः शूरो मुनिर्मौनी दिगम्बरः सर्वायुधिः सर्वसहः सर्वकृत्शङ्करप्रभुः इत्यष्टरशतसङ्ख्याभिर्नामभिः संस्तुतो मयः इत्यष्टशतनामेदं यः पठेन्नित्यसो नरः सोऽर्थी यशः समाप्नोति श्रेयः सकलसम्पदः सोऽर्थी यशः समाप्नोति श्रेयः सकलसम्पदः। विश्वकर्मस्तोत्रम् न भूमिर्न जलं चैव न तेजो न च वायवः नाकाशं च न वित्तं च न बुद्धीन्द्रियगोचराः न च ब्रह्मा न विष्णुश्च न रुद्रश्च तारकाः सर्वशून्या निरालम्बा स्वयंभूता विराटसत् सदा परात्मा विश्वात्मा विश्वकर्मा सदाशिवः श्रितमध्यतमध्यस्थं ब्रह्मादिसुरसेवितं लोकाध्यक्षं भजेऽहं त्वां विश्वकर्माणमव्ययम् प्राकादिदिङ्मुखोत्पन्नो सनकश्च सनातनः अभुवनस्य प्रत्नस्य सुपर्णस्य नमाम्यहम् अखिलभुवनबीजकारणं प्रणवतत्त्वं प्रणवमयं नमामि पञ्चवक्त्रं जटाधरं पञ्चदशविलोचनं सद्यो जाताननं श्वेतं
च वामदेवं तु कृष्णकम् अघोरं रक्तवर्णं च तत्पुरुषं हरितप्रभम् ईशानं पीतवर्णं च शरीरं हेमवर्णकम् दशबाहुं महाकायं कर्णकुण्डलशोभितं पीताम्बरं पुष्पमालं नागयज्ञोपवीतिनं रुद्राक्षमाला संयुक्तं व्याघ्रचर्मोत्तरीयकं पिनाकमक्षमालाञ्च नागशूलवराम्बुजम् वीणां डमरुकं बाणं शङ्खचक्रधरं तथा कोटिसूर्यप्रतीकाशं सर्वजीवदयापरं विश्वेशं विश्वकर्माणं विश्वनिर्माणकारिणं ऋषिभिः सनकाद्यैश्च संयुक्तं प्रणमाम्यहम् ऋषिभिः सनकाद्यैश्च संयुक्तं प्रणमाम्यहम् विश्वकर्मस्तोत्रं सम्पूर्णम् विश्वकर्माष्टकम् निरञ्जनो निराकारः निर्विकल्पो मनोहरः निरामयो निजानन्दः निर्विघ्नाय नमो नमः अनादिरप्रमेयश्च अरूपश्च जयाजयः लोकरूपो जगन्नाथः विश्वकर्मन्नमो नमः नमो विश्वविहाराय नमो विश्वविहारिणे नमो विश्वविधाताय नमस्ते विश्वकर्मणे नमस्ते विश्वरूपाय विश्वभूताय ते नमः नमो विश्वात्मभूतात्मन् विश्वकर्मन्नमोऽस्तु ते विश्वायुर्विश्वकर्मा च विश्वमूर्तिः परात्परः विश्वनाथः पिता चैव विश्वकर्मन्नमोऽस्तु ते विश्वमङ्गलमाङ्गल्यः विश्वविद्याविनोदितः विश्वसञ्चारशाली च विश्वकर्मन्नमोऽस्तु ते विश्वैकविधवृक्षश्च विश्वशाखामहाविधः शाखोपशाखाश्च तथा तद्वृक्षो विश्वकर्मणः तद्वृक्षः फलसम्पूर्णः अक्षोभ्यश्च परात्परः अनुपमानो ब्रह्माण्डः बीजमोङ्कारमेव च अनुपमानो ब्रह्माण्डः बीजमोङ्कारमेव च विश्वकर्माष्टकं सम्पूर्णम् विश्वकर्मा नाम अष्टोत्तरशतकं श्रीगणेशाय नमः अस्य श्रीविश्वकर्मनामाष्टोत्तरशतकस्तोत्रमन्त्रस्य ब्रह्मा ऋषिः श्रीविश्वकर्मा देवता अनुष्टुप् छन्दः सर्वाभीष्टसिद्ध्यर्थं श्रीविश्वकर्मप्रीत्यर्थे जपे विनियोगः अथ ध्यानं पञ्चाननो दशभुजाघृतवददीक्षः केयूरहारमणिकुण्डलचण्डतेजाः भस्माङ्कितो मणिमयासनसंस्थितोऽसौ सर्वेश्वरो वसतु मे हृदि विश्वकर्मा ॐ विश्वकर्मा मनुस्त्वष्टा स्थाष्टि च स्थविरो ध्रुवः विष्णुर्वैश्वानरो योगी शिल्पाचार्यः क्रियापरः अमयि निर्भयः शान्तः सत्यव्यामः सतां प्रियः लोकाध्यक्षः सुराध्यक्षो वर्धो भयदो वरः मयो मन्द्रर्महातेजाः शिवयोगी हरिप्रियः कायदः कयदः कान्तः
कुलीनः कौशलप्रदः दाता सत्यः स्वराड्विभुः गृहस्थाश्रमिणो मतिः वनवासी महामायो रूपाध्यक्षो ह्यचिन्तितः स्वापनः शाग्रशोचिन्त्यः कौशलः कर्मठो नरः जटिमुण्डे शिखी देवः संवृत्ताङ्गपिशाचराट् शास्त्रविधिर्विधिकरो लोके सः पावनः परः हरो बुद्धिप्रदोऽनन्तः सत्यसङ्कल्प ईश्वरः सत्यकामः सत्यरुचिः सत्यार्थः सम्भवः शिवः नादप्रियो बोधकर्ता करुणा श्रीरायुधप्रियः घनाखड्गे ध्वजी वर्मी शूली चक्री कपालभृत् अजरो प्रणवो व्यक्तो व्यक्तः कृष्णो यजुर्रविः यज्ञयुज्यो महान् स्पष्टः सोऽयि सम्राड्भवो भवः नाथः शिल्पी कविः शूरो मुनिर्मौनी दिगम्बरः सर्वायुधि सर्वसहः सर्वकृत्शङ्करप्रभुः इत्यष्टरशतसङ्ख्याभिर्नामभिः संस्तुतो मयः इत्यष्टशतनामेदं यः पठेन्नित्यसो नरः सोऽर्थी यशः समाप्नोति श्रेयः सकलसम्पदः सोऽर्थी यशः समाप्नोति श्रेयः सकलसम्पदः विश्वकर्मस्तोत्रम् न भूमिर्न जलं चैव न तेजो न च वायवः नाकाशं च न वित्तं च न बुद्धीन्द्रियगोचराः न च ब्रह्मा न विष्णुश्च न रुद्रश्च तारकाः सर्वशून्या निरालम्बा स्वयंभूता विराटसत् सदा परात्मा विश्वात्मा विश्वकर्मा सदाशिवः श्रितमध्यतमध्यस्थं ब्रह्मादिसुरसेवितं लोकाध्यक्षं भजेऽहं त्वां विश्वकर्माणमव्ययम् प्राकादिदिङ्मुखोत्पन्नो सनकश्च सनातनः अभुवनस्य प्रत्नस्य सुपर्णस्य नमाम्यहम् अखिलभुवनबीजकारणं प्रणवतत्त्वं प्रणवमयं नमामि पञ्चवक्त्रं जटाधरं पञ्चदशविलोचनं सद्यो जाताननं श्वेतं च वामदेवं तु कृष्णकम् अघोरं रक्तवर्णं च तत्पुरुषं हरितप्रभम् ईशानं पीतवर्णं च शरीरं हेमवर्णकं दशबाहुं महाकायं कर्णकुण्डलशोभितं पीताम्बरं पुष्पमालं नागयज्ञोपवीतिनं रुद्राक्षमाला संयुक्तं व्याघ्रचर्मोत्तरीयकं पिनाकमक्षमालाञ्च नागशूलवराम्बुजं वीणां डमरुकं बाणं शङ्खचक्रधरं तथा कोटिसूर्यप्रतीकाशं सर्वजीवदयापरं विश्वेशं विश्वकर्माणं विश्वनिर्माणकारिणं ऋषिभिः सनकाद्यैश्च संयुक्तं प्रणमाम्यहम् ऋषिभिः सनकाद्यैश्च संयुक्तं प्रणमाम्यहम् विश्वकर्मस्तोत्रं सम्पूर्णम् विश्वकर्माष्टकम् निरञ्जनो निराकारः निर्विकल्पो मनोहरः
निरामयो निजानन्दः निर्विघ्नाय नमो नमः। अनादिरप्रमेयश्च अरूपश्च जयाजयः लोकरूपो जगन्नाथः विश्वकर्मन्नमो नमः। नमो विश्वविहाराय नमो विश्वविहारिणे नमो विश्वविधाताय नमस्ते विश्वकर्मणे नमस्ते विश्वरूपाय विश्वभूताय ते नमः। नमो विश्वात्मभूतात्मन् विश्वकर्मन्नमोऽस्तु ते। विश्वायुर्विश्वकर्मा च विश्वमूर्तिः परात्परः विश्वनाथः पिता चैव विश्वकर्मन्नमोऽस्तु ते। विश्वमङ्गलमाङ्गल्यः विश्वविद्याविनोदितः विश्वसञ्चारशाली च विश्वकर्मन्नमोऽस्तु ते। विश्वैकविधवृक्षश्च विश्वशाखामहाविधः शाखोपशाखाश्च तथा तद्वृक्षो विश्वकर्मणः। तद्वृक्षः फलसम्पूर्णः अक्षोभ्यश्च परात्परः अनुपमानो ब्रह्माण्डः बीजमोङ्कारमेव च। अनुपमानो ब्रह्माण्डः बीजमोङ्कारमेव च। विश्वकर्माष्टकं सम्पूर्णम्। विश्वकर्मा नाम अष्टोत्तरशतकं। श्रीगणेशाय नमः। अस्य श्रीविश्वकर्मनामाष्टोत्तरशतकस्तोत्रमन्त्रस्य ब्रह्मा ऋषिः श्रीविश्वकर्मा देवता अनुष्टुप् छन्दः सर्वाभीष्टसिद्ध्यर्थं श्रीविश्वकर्मप्रीत्यर्थे जपे विनियोगः। अथ ध्यानम्। पञ्चाननो दशभुजाघृतवददीक्षः केयूरहारमणिकुण्डलचण्डतेजाः भस्माङ्कितो मणिमयासनसंस्थितोऽसौ सर्वेश्वरो वसतु मे हृदि विश्वकर्मा। ॐ विश्वकर्मा मनुस्त्वष्टा स्थाष्टि च स्थविरो ध्रुवः विष्णुर्वैश्वानरो योगी शिल्पाचार्यः क्रियापरः अमयि निर्भयः शान्तः सत्यव्यामः सतां प्रियः लोकाध्यक्षः सुराध्यक्षो वर्धो भयदो वरः मयो मन्द्रर्महातेजाः शिवयोगी हरिप्रियः कायदः कयदः कान्तः कुलीनः कौशलप्रदः दाता सत्यः स्वराड्विभुः गृहस्थाश्रमिणो मतिः वनवासी महामायो रूपाध्यक्षो ह्यचिन्तितः स्वापनः शाग्रशोचिन्त्यः कौशलः कर्मठो नरः जटिमुण्डी शिखी देवः संवृत्ताङ्गपिशाचराट् शास्त्रविधिर्विधिकरो लोके सह पावनः परः हरो बुद्धिप्रदोऽनन्तः सत्यसङ्कल्प ईश्वरः सत्यकामः सत्यरुचिः सत्यार्थः सम्भवः शिवः नादप्रियो बोधकर्ता करुणा श्रीरायुधप्रियः घनाखड्गी ध्वजीवर्मी शूली चक्री कपालभृत् अजरो प्रणवो व्यक्तो व्यक्तः कृष्णो यजुर्डविः यज्ञयुज्यो महान् स्पष्टः शोयी सम्राड्भवो भवः नाथः शिल्पी कविः शूरो मुनिर्मौनी दिगम्बरः सर्वायुधिः सर्वसहः सर्वकृत्शङ्करप्रभुः इत्यष्टरशतसङ्ख्याभिर्नामभिः संस्तुतो मयः इत्यष्टशतनामेदं
यः पठेन्नित्यसो नरः सोऽर्थी यशः समाप्नोति श्रेयः सकलसम्पदः सोऽर्थी यशः समाप्नोति श्रेयः सकलसम्पदः विश्वकर्म स्तोत्रम् न भूमिर्न जलं चैव न तेजो न च वायवः नाकाशं च न वित्तं च न बुद्धीन्द्रियगोचराः न च ब्रह्मा न विष्णुश्च न रुद्रश्च तारकाः सर्वशून्या निरालम्बा स्वयंभूता विराटसत् सदा परात्मा विश्वात्मा विश्वकर्मा सदाशिवः श्रितमध्यतमध्यस्थं ब्रह्मादिसुरसेवितं लोकाध्यक्षं भजेऽहं त्वां विश्वकर्माणमव्ययम् प्राकादिदिङ्मुखोत्पन्नो सनकश्च सनातनः अभुवनस्य प्रत्नस्य सुपर्णस्य नमाम्यहम् अखिलभुवनबीजकारणं प्रणवतत्त्वं प्रणवमयं नमामि पञ्चवक्त्रं जटाधरं पञ्चदशविलोचनं सद्यो जाताननं श्वेतं च वामदेवं तु कृष्णकम् अघोरं रक्तवर्णं च तत्पुरुषं हरितप्रभम् ईशानं पीतवर्णं च शरीरं हेमवर्णकं दशबाहुं महाकायं कर्णकुण्डलशोभितं पीताम्बरं पुष्पमालं नागयज्ञोपवीतिनं रुद्राक्षमाला संयुक्तं व्याघ्रचर्मोत्तरीयकं पिनाकमक्षमालाञ्च नागशूलवराम्बुजं वीणां डमरुकं बाणं शङ्खचक्रधरं तथा कोटिसूर्यप्रतीकाशं सर्वजीवदयापरं विश्वेशं विश्वकर्माणं विश्वनिर्माणकारिणं ऋषिभिः सनकाद्यैश्च संयुक्तं प्रणमाम्यहम् ऋषिभिः सनकाद्यैश्च संयुक्तं प्रणमाम्यहम् विश्वकर्मस्तोत्रं सम्पूर्णम् विश्वकर्माष्टकम् निरञ्जनो निराकारः निर्विकल्पो मनोहरः निरामयो निजानन्दः निर्विघ्नाय नमो नमः अनादिरप्रमेयश्च अरूपश्च जयाजयः लोकरूपो जगन्नाथः विश्वकर्मन्नमो नमः नमो विश्वविहाराय नमो विश्वविहारिणे नमो विश्वविधाताय नमस्ते विश्वकर्मणे नमस्ते विश्वरूपाय विश्वभूताय ते नमः नमो विश्वात्मभूतात्मन् विश्वकर्मन्नमोऽस्तु ते विश्वायुर्विश्वकर्मा च विश्वमूर्तिः परात्परः विश्वनाथः पिता चैव विश्वकर्मन्नमोऽस्तु ते विश्वमङ्गलमाङ्गल्यः विश्वविद्याविनोदितः विश्वसञ्चारशाली च विश्वकर्मन्नमोऽस्तु ते विश्वैकविधवृक्षश्च विश्वशाखामहाविधः शाखोपशाखाश्च तथा तद्वृक्षो विश्वकर्मणः तद्वृक्षः फलसम्पूर्णः अक्षोभ्यश्च परात्परः अनुपमानो ब्रह्माण्डः
बीजमोङ्कारमेव च अनुपमानो ब्रह्माण्डः बीजमोङ्कारमेव च विश्वकर्माष्टकं सम्पूर्णम् विश्वकर्मा नाम अष्टोत्तरशतकं श्रीगणेशाय नमः। अस्य श्रीविश्वकर्मनामाष्टोत्तरशतकस्तोत्रमन्त्रस्य ब्रह्मा ऋषिः श्रीविश्वकर्मा देवता अनुष्टुप् छन्दः सर्वाभीष्टसिद्ध्यर्थं श्रीविश्वकर्मप्रीत्यर्थे जपे विनियोगः। अथ ध्यानम् पञ्चाननो दशभुजाघृतवददीक्षः केयूरहारमणिकुण्डलचण्डतेजाः भस्माङ्कितो मणिमयासनसंस्थितोऽसौ सर्वेश्वरो वसतु मे हृदि विश्वकर्मा। ॐ विश्वकर्मा मनुस्त्वष्टा स्थाष्टि च स्थविरो ध्रुवः विष्णुर्वैश्वानरो योगे शिल्पाचार्यः क्रियापरः अमयि निर्भयः शान्तः सत्यव्यामः सतां प्रियः लोकाध्यक्षः सुराध्यक्षो वर्धो भयदो वरः मयो मन्द्रर्महातेजाः शिवयोगी हरिप्रियः कायदः कयदः कान्तः कुलीनः कौशलप्रदः दाता सत्यः स्वराड्विभुः गृहस्थाश्रमिणो मतिः वनवासी महामायो रूपाध्यक्षो ह्यचिन्तितः स्वापनः शाग्रशोचिन्त्यः कौशलः कर्मठो नरः जटिमुण्डे शिखी देवः संवृत्ताङ्गपिशाचराट् शास्त्रविधिर्विधिकरो लोके सह पावनः परः हरो बुद्धिप्रदोऽनन्तः सत्यसङ्कल्प ईश्वरः सत्यकामः सत्यरुचिः सत्यार्थः सम्भवः शिवः नादप्रियो बोधकर्ता करुणा श्रीरायुधप्रियः घनाखड्गे ध्वजीवर्मि शूली चक्रे कपालभृत् अजरो प्रणवो व्यक्तो व्यक्तः कृष्णो यजुर्रविः यज्ञयुज्यो महान् स्पष्टः सोऽयि सम्राड्भवो भवः नाथः शिल्पी कविः शूरो मुनिर्मौनी दिगम्बरः सर्वायुधिः सर्वसहः सर्वकृत्शङ्करप्रभुः इत्यष्टरशतसङ्ख्याभिर्नामभिः संस्तुतो मयः इत्यष्टशतनामेदं यः पठेन्नित्यसो नरः सोऽर्थी यशः समाप्नोति श्रेयः सकलसम्पदः सोऽर्थी यशः समाप्नोति श्रेयः सकलसम्पदः। विश्वकर्मस्तोत्रम् न भूमिर्न जलं चैव न तेजो न च वायवः नाकाशं च न वित्तं च न बुद्धीन्द्रियगोचराः न च ब्रह्मा न विष्णुश्च न रुद्रश्च तारकाः सर्वशून्या निरालम्बा स्वयंभूता विराटसत् सदा परात्मा विश्वात्मा विश्वकर्मा सदाशिवः श्रितमध्यतमध्यस्थं ब्रह्मादिसुरसेवितं लोकाध्यक्षं भजेऽहं त्वां विश्वकर्माणमव्ययम् प्राकादिदिङ्मुखोत्पन्नो सनकश्च सनातनः अभुवनस्य प्रत्नस्य सुपर्णस्य नमाम्यहम् अखिलभुवनबीजकारणं प्रणवतत्त्वं प्रणवमयं नमामि पञ्चवक्त्रं जटाधरं
पञ्चदशविलोचनं सद्यो जाताननं श्वेतं च वामदेवं तु कृष्णकम् अघोरं रक्तवर्णं च तत्पुरुषं हरितप्रभम् ईशानं पीतवर्णं च शरीरं हेमवर्णकम् दशबाहुं महाकायं कर्णकुण्डलशोभितं पीताम्बरं पुष्पमालं नागयज्ञोपवीतिनं रुद्राक्षमालासंयुक्तं व्याघ्रचर्मोत्तरीयकं पिनाकमक्षमालाञ्च नागशूलवराम्बुजम् वीणां डमरुकं बाणं शङ्खचक्रधरं तथा कोटिसूर्यप्रतीकाशं सर्वजीवदयापरं विश्वेशं विश्वकर्माणं विश्वनिर्माणकारिणं ऋषिभिः सनकाद्यैश्च संयुक्तं प्रणमाम्यहम् ऋषिभिः सनकाद्यैश्च संयुक्तं प्रणमाम्यहम् विश्वकर्मस्तोत्रं सम्पूर्णम् विश्वकर्माष्टकम् निरञ्जनो निराकारः निर्विकल्पो मनोहरः निरामयो निजानन्दः निर्विघ्नाय नमो नमः अनादिरप्रमेयश्च अरूपश्च जयाजयः लोकरूपो जगन्नाथः विश्वकर्मन्नमो नमः नमो विश्वविहाराय नमो विश्वविहारिणे नमो विश्वविधाताय नमस्ते विश्वकर्मणे नमस्ते विश्वरूपाय विश्वभूताय ते नमः नमो विश्वात्मभूतात्मन् विश्वकर्मन्नमोऽस्तु ते विश्वायुर्विश्वकर्मा च विश्वमूर्तिः परात्परः विश्वनाथः पिता चैव विश्वकर्मन्नमोऽस्तु ते विश्वमङ्गलमाङ्गल्यः विश्वविद्याविनोदितः विश्वसञ्चारशाली च विश्वकर्मन्नमोऽस्तु ते विश्वैकविधवृक्षश्च विश्वशाखामहाविधः शाखोपशाखाश्च तथा तद्वृक्षो विश्वकर्मणः तद्वृक्षः फलसम्पूर्णः अक्षोभ्यश्च परात्परः अनुपमानो ब्रह्माण्डः बीजमोङ्कारमेव च अनुपमानो ब्रह्माण्डः बीजमोङ्कारमेव च विश्वकर्माष्टकं सम्पूर्णम् विश्वकर्मा नाम अष्टोत्तरशतकम् श्रीगणेशाय नमः अस्य श्रीविश्वकर्मनामाष्टोत्तरशतकस्तोत्रमन्त्रस्य ब्रह्मा ऋषिः श्रीविश्वकर्मा देवता अनुष्टुप् छन्दः सर्वाभीष्टसिद्ध्यर्थं श्रीविश्वकर्मप्रीत्यर्थे जपे विनियोगः अथ ध्यानम् पञ्चाननो दशभुजाघृतवददीक्षः केयूरहारमणिकुण्डलचण्डतेजाः भस्माङ्कितो मणिमयासनसंस्थितोऽसौ सर्वेश्वरो वसतु मे हृदि विश्वकर्मा ॐ विश्वकर्मा मनुस्त्वष्टा स्थाष्टि च स्थविरो ध्रुवः विष्णुर्वैश्वानरो योगी शिल्पाचार्यः क्रियापरः अमयि निर्भयः शान्तः सत्यव्यामः सतां प्रियः लोकाध्यक्षः सुराध्यक्षो वर्धो भयदो वरः
मयो मन्द्रर्महातेजाः शिवयोगी हरिप्रियः कायदः कयदः कान्तः कुलीनः कौशलप्रदः दाता सत्यः स्वराड्विभुः गृहस्थाश्रमिणो मतिः वनवासी महामायो रूपाध्यक्षो ह्यचिन्तितः स्वापनः शाग्रशोचिन्त्यः कौशलः कर्मठो नरः जटिमुण्डे शिखी देवः संवृत्ताङ्गपिशाचराट् शास्त्रविधिर्विधिकरो लोके सः पावनः परः हरो बुद्धिप्रदोऽनन्तः सत्यसङ्कल्प ईश्वरः सत्यकामः सत्यरुचिः सत्यार्थः सम्भवः शिवः नादप्रियो बोधकर्ता करुणाश्रीरायुधप्रियः घनखड्गे ध्वजीवर्मि शूली चक्रे कपालभृत् अजरो प्रणवो व्यक्तो व्यक्तः कृष्णो यजुर्डविः यज्ञयुज्यो महान् स्पष्टः सोऽयि सम्राड्भवो भवः नाथः शिल्पी कविः शूरो मुनिर्मौनी दिगम्बरः सर्वायुधिः सर्वसहः सर्वकृत्शङ्करप्रभुः इत्यष्टरशतसङ्ख्याभिर्नामभिः संस्तुतो मयः इत्यष्टशतनामेदं यः पठेन्नित्यसो नरः सोऽर्थी यशः समाप्नोति श्रेयः सकलसम्पदः सोऽर्थी यशः समाप्नोति श्रेयः सकलसम्पदः।